वयं पश्यामः इदानीं जग श्री जगन्नाथस्य नन्दिघोषरथे उत्सव मूर्तेः स्थापनं भवति इति भवन्तः पश्यन्तु। अयं तत्र भगवान् जगन्नाथः विशालाभ्यां वर्तुलाभ्यां स्वीयनेत्राभ्यां जगत् पश्यति। ये सन्ति नर्तकाः, ओडिशी नृत्य प्रदर्शकाः सन्ति, उत्कलीय कलायाः उत्कलीय संस्कृतेः प्रसारकाः सन्ति। भगवतः तृप्त्यर्थम् अत्र ते नर्तकाः नृत्यं कुर्वन्ति। पश्यन्तु जुगलनृत्यम्, उभौ नर्तकौ कथं नृत्यं कुरुतः, गीतगानेन सह अभिनयेन सह प्रभोः पुरतः नृत्यं कुरु। सः नृत्यप्रियः, स उत्सवप्रियः भवति, स लीलामयः प्रभुः, महाप्रभुः जगन्नाथः। सः दारुदेवतारूपेण प्रसिद्धः। ऋग्वेदे श्रीजगन्नाथस्य दारुविग्रहविषये वर्णना प्राप्यते। अदो यद्दारुप्लवते सिन्धोपारे अपूरुषं तदारभस्वदूर्हणो तेन गच्छ परस्तरम् इत्यादि। एवं रूपेण तत्र जगन्नाथः पुरुषोत्तमरूपेण अपि वर्णितः वर्तते। एवं तत्र यावन्ति पुराणानि भवन्ति, विशेषतः स्कन्दपुराण, ब्रह्मपुराण, ब्रह्माण्डपुराण, विष्णुपुराण, एतेषु सर्वेषु प्रमुखेषु पुराणेषु भगवता श्रीजगन्नाथस्य तत्त्वस्य सुमहती चर्चा क्रियते। अतः तत्रैव सप्रसङ्गम् उच्यते, नीलाक्ष्यं माधवं दृष्ट्वा किं चकार पितामहः, तद्दर्शने क्षणान् अष्टदेहबन्धं च वायसं, नीलाद्रौ माधवं दृष्ट्वा साष्टाङ्गं प्रणिपत्य च तुष्टावस जगन्नाथं स्वाधिकारदृढस्थितौ इति तत्र चर्चा कृता वर्तते। एवमेव ये आधुनिकाः कवयः भवन्ति तेऽपि भगवतः कृते नैवेद्यं समर्पयन्ति, भक्तिभावं समर्पयन्ति। कथं चतुर्धामूर्तिकल्पनं तत्र तद् विचित्रमयं भवति। तत्र तद् आधुनिकाः कवयः कथयन्ति अत्र भगवतः दारुरूपस्य एवं च चतुर्धा मूर्तिपरिकल्पनस्य या विचित्रता दृश्यते। विचित्रं ते रूपं पुनरपि विचित्रश्च महिमा, विचित्रस्ते दारुद्भवनव तनोर्धारणविधि, विचित्रं तद्वत्ते दिवसरजनीयापनमहो जगन्नाथो नाथो मम हृदयनाथो विजयताम्। इदानीं दर्शनं कुर्वन्तु भवन्तः, कृतार्थाः भवन्तु भवन्तः। स्कन्दपुराणे श्रीजगन्नाथः कृष्णवर्णः, श्रीबलभद्रः श्वेतवर्णः, देवी सुभद्रा पीतवर्णा, चक्रराज सुदर्शनश्च रक्तवर्णश्चेति वर्णितमस्ति। एवं नीलाभ्रश्यामलं विष्णुं संख्यन्तु धवलं बलं, रक्तं सुदर्शनं चक्रं सुभद्रां कुङ्कुमारुणां। भक्तकविः अतिबड़ी श्रीजगन्नाथदास गोस्वामी, यः खलु ओडिशाराज्ये ओडिया भागवत ग्रंथस्य रचयिता इति पूज्यते। एवं च अत्र भक्तिपरम्परायां यद् पञ्चसखा युगे यः प्रमुखः कविः आसीत्, महाप्रभो श्रीजगन्नाथस्य परमभक्तः आसीत्, सः तदीये उपासनाशतके इत्थं लिखति, कथं चतुर्धामूर्तिः विराजते तत्र श्रीमन्दिरे। यथैव ब्रह्माण्डे सुरमनुजदेहेष्वपि तथा जगन्नाथो भद्रा वसति बलभद्रश्च नियतम्, तथा ज्योतिश्चक्रे बहुपवननाडी नियमिते तुरीयान्ते धाम प्रभवति हरिः कालकलया। एवमेव तत्र ये कवयः सन्ति, ये महाकवयः सन्ति, ते बहुधा भगवतः स्तुतिं कुर्वन्ति। इदानीं पश्यन्तु तत्र पुष्पाणि नीयन्ते, पुष्पसेवा, तत्र पुष्पमाला। यतोहि अयं तु भवति भूषणप्रियः प्रभुः, अयम् अलङ्कारप्रियः प्रभुः, अतः एतस्य प्रभोः कृते कथं पुष्पमालाभिः तत्र तुलसीदलैः कथं तत्र अलङ्करणं विधास्यते इति सेवकाः तत्र पुष्पाणि आनीय आगच्छन्ति, माला आनीय आगच्छन्ति, तुलसीदलस्य तत्र अलङ्करणं कुर्वन्ति भवन्तः, पश्यन्तु भवन्तः। एवमेव श्रीक्षेत्रे चतुर्धामूर्तिः तरुणाभिनिर्मिता वर्तते। वेदान्तशास्त्रे दारुब्रह्म एव सांसारिकदुःखं दूरीकृत्य अव्ययं सुखं प्रददाति इति स्कन्दपुराणे यदुच्यते, तदत्र वयम् आलोचयितुं शक्नुमः। दीयति संसारदुःखानि, ददाति सुखमव्ययं, तस्मात् दारुमयं ब्रह्म वेदान्तेषु उपगीयते। एवं तन्त्रयामलग्रन्थे उच्यते, भारते चुत्कले देशे भूस्वर्गे पुरुषोत्तमे दारुरूपी जगन्नाथो भक्तानाम् अभयप्रदः, अयं दारुमूर्तिधरः श्रीनीलाद्रिशः सर्वदा सर्वथा सर्वैः उपास्यः इति कवयो वदन्ति। रथत्रयस्य सौन्दर्यम् अवलोकयामः वयं, बडदाण्डे श्रीमन्दिरस्य सिंहद्वारस्य पुरतः रथत्रयं मन्दिरत्रयमिवाभाति, अत्र रथत्रये चतुर्धामूर्तिः विराजते इति वयं पश्यामः अवलोकयामः। अतः तत्र भक्तः प्रार्थनां करोति, हे प्रभो
योदारु ब्रह्ममूर्ति प्रणवतनुधरः सर्ववेदान्तसारः भक्तानां कल्पवृक्षो।